मत्स्य पुराणम् नवाधिकशततमोऽध्यायः। प्रयागस्य तीर्थराजत्वकथनम्। मार्कण्डेय उवाच। श्रुतं मे ब्रह्मणा प्रोक्तं पुराणे ब्रह्मसम्भवे तीर्थानां तु सहस्राणि शतानि नियुतानि च सर्वे पुण्या पवित्राश्च गतिश्च परमा स्मृता। सोमतीर्थं महापुण्यं महापातकनाशनं स्नानमात्रेण राजेन्द्र पुरुषां तारयेच्च तम्। तस्मात् सर्वप्रयत्नेन तत्र स्नानं समाचरेत्। युधिष्ठिर उवाच। पृथिव्यां नैमेषं पुण्यम् अन्तरिक्षे च पुष्करम् त्रयाणामपि लोकानां कुरुक्षेत्रं विशिष्यते। सर्वाणि तानि सन्त्यज्य कथमेकं प्रशंससि अप्रमाणं तु तत्रोक्तम् अश्रद्धेयम् अनुत्तमम्। गतिं च परमां दिव्यां भोगांश्चैव यथेप्सितान् किमर्थम् अल्पयोगेन बहुधर्मं प्रशंससि एतन्मे संशयं ब्रूहि यथा दृष्टं यथा श्रुतम्। मार्कण्डेय उवाच। अश्रद्धेयं न वक्तव्यं प्रत्यक्षमपि यद्भवेत् नरस्याश्रद्धधानस्य पापोपहत चेतसः। अश्रद्धधानो ह्यशुचिर्दुर्मतिस्त्यक्तमङ्गलः एते पातकेन सर्वे तेनेदं भाषितं त्वया। शृणु प्रयागमाहात्म्यं यथा दृष्टं यथा श्रुतं प्रत्यक्षं च परोक्षं च यथान्यस्तं भविष्यति। यथैवान्यदृष्टं च यथा दृष्टं यथा श्रुतं शास्त्रं प्रमाणं कृत्वा च युज्यते योगमात्मनः। क्लिश्यते च परस्तत्र नैव योगम् अवाप्नुयात् जन्मान्तरसहस्रेभ्यो योगो लभ्येत मानवैः। यथा योगसहस्रेण योगो लभ्येत मानवैः यस्तु सर्वाणि रत्नानि ब्राह्मणेभ्यः प्रयच्छति तेन दानेन दत्तेन योगं नाभ्येति मानवः। प्रयागे तु मृतस्येदं सर्वं भवति नान्यथा। प्रधानहेतुं वक्ष्यामि श्रद्धधत्स्व च भारत। यथा सर्वेषु भूतेषु ब्रह्म सर्वत्र दृश्यते ब्राह्मणे वास्ति यत्किञ्चित् अब्राह्मम् इति उच्यते। एवं सर्वेषु भूतेषु ब्रह्म सर्वत्र पूज्यते। तथा सर्वेषु लोकेषु प्रयागं पूजयेत् बुधः पूज्यते तीर्थराजस्तु सत्यमेव युधिष्ठिर। ब्रह्मापि स्मरते नित्यं प्रयागं तीर्थमुत्तमम् तीर्थराजम् अनुप्राप्य न चान्यत् किञ्चिदर्हति। को हि देवत्वमाप्नोति
त्वम् आसाद्य मनुष्यत्वं चिकीर्षति अनेनैवोपमानेन त्वं ज्ञास्यसि युधिष्ठिर यथा पुण्योत्तमं चास्ति तथैव कथितं मया युधिष्ठिर उवाच श्रुतं चेदं त्वया प्रोक्तं विस्मितोऽहं पुनः पुनः कथं योगेन तत्प्राप्तिः स्वर्गवासस्तु कर्मणा दाता वै लभते भोगान् गां च यत्कर्मणः फलम् तानि कर्माणि पृच्छामि पुनस्ते प्राप्यते मयि मार्कण्डेय उवाच शृणु राजन् महाबाहो यथोक्तकरणं मही गामग्निं ब्राह्मणं शास्त्रं काञ्चनं सलीलं स्त्रियः मातरं पितरं चैव ये निन्दन्ति नराधमाः न तेषाम् ऊर्ध्वगमनम् इदमाह प्रजापतिः एवं योगस्य सम्प्राप्ते स्थानं परमदुर्लभम् गच्छन्ति नरकं घोरं ये नराः पापकर्मिणः हस्त्यश्वं गामनड्वाहं मणिमुक्तादि काञ्चनम् परोक्षं हरते यस्तु पश्चाद्दानं प्रयच्छति न ते गच्छन्ति वै स्वर्गं दातारो यत्र भोगिनः अनेन कर्मणा युक्ताः पच्यन्ते नरके पुनः एवं योगं च धर्मं च दातारं च युधिष्ठिर यथा सत्यम् असत्यं वा अस्ति नास्तीति यत्फलम् निरुक्तं तु प्रवक्ष्यामि यथाह स्वयमंशुमान् निरुक्तं तु प्रवक्ष्यामि यथाह स्वयमंशुमान् इति श्रीमत्स्ये महापुराणे प्रयागमाहात्म्ये नवाधिकशततमोऽध्यायः।